याबरोबरच स्वस्ती वाचन होणार आहे. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ नवमोऽध्यायः. श्रीभगवानुवाच इदं तु ते गुह्यतं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्. राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्. अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्तमनि. मया तद्विदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमेश्वरम्. भूतभृन्नश्च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि इत्युपधारय. सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहं. प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः. भूतग्रामिमं कृत्स्नं वशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय. उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्. हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीतनुमाश्रितं. परं भावमजानन्तो मम भूतमहेश्वरम्. मोघाशा मोघकर्माणो मोघज्ञानाविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः. महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः. अनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः. नमस्तस्यञ्च मां भक्त्या मुक्तयुक्ता उपासते. ज्ञानयज्ञेन चाप्यन्य यजन्ते मामुपासते. एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्. अहं कर्तुरहं यज्ञं स्वदाहमहमौषधं. मन्त्रोऽहं हमेवाच महमग्निरहं भूतं. पितामहस्य जगतो माता धाता पितामहं. वेद्यं पवित्रमोकार रुक्साम यजुरेव च. गतिर्भर्ता प्रभुस्साक्षी निवासः शरणं सुहृत्. प्रभवप्रलयस्थानं निधानं बीजमव्ययं. तपाम्यहमहं वर्षं निगृह्णामि सृजामि च. अमृतं चैव मृत्युश्च सदस्य चाहमर्जुनं. ते विद्या मां सोमपाः भूतपापा यज्ञनिष्ठा स्वर्गतिं प्रार्थयन्ते. ते पुण्यमासाद्य सुरेन्द्रलोकं मश्नन्ति दिव्यान् दिवि देवभोगानभ. ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति. एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते. अनन्याश्चिन्तयन्तो मां चिन्तयन्तो मां ये जनाः पर्युपासते. तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्. एप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः. तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम्.
अमी सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेजा यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्तः प्रणश्यति तदहं भक्तयुपरतमश्नामि प्रयतात्मनः यत्करोषि यद्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने हि सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेद् सुदुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्य सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य तेऽपि स्युपापयोनयः ते शास्तता शूद्रा तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्ततः अन्त्यं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि मानं मत्परायणः ॐ तस्यैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजयोगो नाम नवमोऽध्यायः। हरे नमः हरे नमः हरे नमः। धन्यवाद।